कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मीस्वयं वरणमङ्गलदीपिताभिः सेवाभिरम्ब तव पादसरोजमूरे नाकारिकिं मनसि भाग्यवताञ्जनानाम् एतावदेवजननिःस्पृहणीयमस्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यतरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधयाप्लुतस्य नामकनुषाः कति न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकस्य एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव करोति लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनं तारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेपि ह्रीङ्कारमेव तव नाम गृणन्ति वेदाः मातस्त्रिकोणनिनये त्रिपुरे त्रिनेत्रे यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने स लोकपाल न्तुः पुरामधिकलं परिपीयमानः क्रूरः कथं न भविता गरलस्य नाश्वासनाय यदि मातरिदन्तवार्धं देहस्य शश्वतमृता प्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवित्वदङ्घ्रिसरसीरुहयोः प्रणामः किञ्च स्फुरं मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति ल्पद्रुमैरभिमतप्रतिपादनेषु तारुण्यवारिधिभिरम्बभवत्कटाक्षैः आलोकयत्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रींह्रीमिति प्रतिदिनं जपतान्तवाख्या किं नाम दुर्लभमिह त्रिपुराधिवासे माला किरीटमदवारणमाननीया तान् सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशङ्कलयन्तु नान्यम् कल्पो ओम महासिंहाय नम ओम दिव्य सिंहाय नम ओं महाबलायन नम ओं मुग्र सिंहाय नम ओं महादेवाय नम ओम स्तंभजाए नम ओम मुग्रलोचनाय नम ओम रौद्राय नम ओम सौवादुताय नम ओम श्रीमते नम ओम योगानंदय नम ओम त्रिविक्रमाय नम ओम हरिये नम ओम कोलाहलाय नम ओम चिक्रणे नम ओम विजयाय नम ओम जयवर्धनाय नम ओम पंचाननाय नम ओम परब्रह्मणे नम ओम मघोराय नम ओम घोरविकक्रमा नम ओं ज्वालामुखाय नम ओं ज्वाला नम ओं महाज्वालाय नम ओं महाप्रभु नम ओं निटलाक्षा नम ओं सहस्राक्षाय नम ओं दुर्निरीक्षाय नम ओम प्रतापनाय नम ओम महाद्रंश्रायताय नम ओं प्राज्ञाए नम ओं चंडकोपिने नम ओं सदाशिवाय नम ओम हिण्यकद्वंसने नम ओं दैत्यदान भंजनायन नम ओं गुणभद्राय नम ओं महाभद्राय नम ओं बलभद्राय नम ओं सुभद्रकाय नम ओं कर नम ओं विकरणा नम ओं विकर्ते नम ओं सर्वकर्काय नम ओं शिमशुनाराय नम ओं त्रिलोकात्में नम ओं ईशाय नम ओं सर्वेराय नम ओं विभवे नम ओं भैरवाडंबराय नम ओम दिव्याय नम ओं अच्छुताय नम कवि माधवाय नम ओम मनोंक्ष नम ओम अक्षराय नम ओम शर्वाय नम ओम वरमालिने नम ओम वरप्रदाय नम ओम विश्ववराय नम ओम अद्भुताय नम ओम भव्याय नम ओम श्री विष्णव नम ओं पुरुषोत्तमाय नम ओं मनखास्त्रय नम ओं नखास््राय नम ओं सूर्यज्योतिषे नम ओम सुरेश्वराय नम ओम सहस्र बाहुवे नमः ओम सर्वज्ञाय नमः ओम सर्वसिद्ध्य प्रदायकाय नमः ओम वज्रनुष्ठाय नमः ओम वज्रकाय नमः ओम महानंदाय नमः ओम परंतपाय नमः ओम सर्वमन्त्रैक रूपाय नमः श्रीमदात्मने गुणैकासिन्धवे नमः शिवाय धामलेष धूतकोक बन्धवे नमः शिवाय नामशेषिता नमद्धबान्धवे नमः शिवाय पामरेतरप्रधानबन्धवे नमः शिवाय कालभीतविप्रबालपालते नमः शिवाय शूलभिन्नदुष्टदक्ष फालते नमः शिवायूलकारिवाय पालयाधुनादयालवालते नमः शिवाय वस्तु हेतवे नम शिवाय दुष्ट नमः शिवाय सृष्टि सृष्टिरक्षण धर्मसेतवे नम शिवाय अष्टूर्त वृषेन्द्र केतवे नम शिवाय पापदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारिदिव्यसिन्धुमस्तते नमः शिवाय पापदारिणेलसन्नमस्तते नमः शिवाय शस्तते नमः शिवाय व्योमकेश दिव्यभव्यरूपते नमः शिवाय हेम मेदिनीधरेन्द्रचापते नमः शिवाय नाममात्रदग्धसर्वपापते नमः शिवाय ्रह्ममस्तकावली निबद्धतेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय शिवाय कामनाशनाय शुद्धकर्मणेवाय सामगानजाय मानशर्मणे नमः शिवाय क्षेमकान्तिचाकचक्यवर्मणे नमः शिवाय शिवाय जन्ममृत्युघोरदुःखहारिणे नमः शिवाय तिन्मयैकरूपदेहधारिणे नमः शिवाय मन्मनोरथावपूर्तिकारिणे नमः शिवाय गताय कामवैरिणे नमः शिवाय यक्षराजबन्धवे दयालवे नमः शिवाय दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय पक्षिराजवाहृच्छयालवे नमः शिवाय

हते सताङ्गते नमः शिवाय राजता चरेन्द्रसानुवासिने नमः शिवाय राजमाननित्यमन्दहासिने नमः शिवाय राजकोरकावतं सभासिने नमः शिवाय नमः शिवाय दीनमानवालिकामधेन वे नमः शिवाय सूनबाणदाहकृशानवे नमः शिवाय स्वानुराधभक्तरत्नसानवे नमः शिवाय शिवाय गणातिशायिने नमः शिवाय सर्वदेवतागणातिशायिने नमः शिवाय पूर्वदेवनाशसंविधायिने नमः शिवाय सर्वम स्तोकभक्तितोऽपि भक्तपोषिणे नमः मा करन्दसारवर्षिभाषिणे नमः शिवाय एकविल् वदानतोऽपि तोषिणे तो नमः शिवाय नैक शोषिणे नमः सर्वजीवरक्षणैकशीलिने नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विद